श्रीलसरस्वती भयंकरी भक्ते भ्यो वरदे देवी त्राहिमाम सुरा सुरार्चिते देवी सुरासुरार्चिते गंधर्व सेविते। पाप हरे देवी त्राहि माम शरणागतम् जटा जूटा समायुक्ते लोल जिह्वांतकारीणी द्रुत बुद्धि करे देवी त्राहि माम शरणागतम् सौम्य क्रोधदरे रूपे चण्ड रूपे नमोस्तुते सृष्टिरूपे नमस्तुभ्यं शरणागतम् जडानां जडतां हन्ती भक्तानां भक्तवत्सला मूढतां हर मे देवि त्राहिमां शरणागतम् वं ह्रुम ह्रुंकारमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि माम शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हरे देवी त्राहि माम शरणागतम् इन्द्रादि वन्दिते करुणामयी तारेताराधिनाथस्ये त्राहिमां शरणागतम् अष्टम्यां च चतुर्दश्यां नवम्यां यः पटेन्नरः षण्मास्यै सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि सङ्ग्रामे जाड्ये दाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति श्रीनीरसरस्वतीस्तोत्रं सम्पूर्णं धन्यवादलु